गं गणपते नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपते च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्धने च विप्तकेशाय च नमः सहस्राक्षाय च धन्वने च नमो गिरिसाय च विष्टाय च नमो मीडुष्टमाय ज्येष्ठमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय संवृधने च नमो अग्र्याय च प्रथमाय च नमः आशवे च अजराय च नमः शीघ्राय च शीभ्याय च नमो ऊर्वर्याय च नमः सवस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुध्न्याय च नमः सोभ्याय च प्रसर्याय च नमो याम्याय क्षेम्याय च नमो उर्वर्याय च कल्याय च नमो श्लोक्याय च वस्वन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च वित्तशवाय च नमः आश्रयनाय च श्रदाय नमः शौराय च विन्दते च नमो वर्मणे च वरोधने च नमः बिल्वने च कवचने च नमः स्मृताय सुधनाय च नमो दन्तुभ्याय च हनन्याय च नमो तृष्णवे च विमर्शाय च नमो दोदाय च बृहदाय च नमो निषङ्गणे च शिधुमते च नमस्तीक्ष्णे च वे च युधने च नमः स्वायुधाय च धन्वने च नमः श्रुत्याय च भट्याय च नमः काट्याय च नीप्याय च नमो सूद्याय सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमः वात्याय च रेश्म्याय च नमः वास्तव्याय च वास्तवाय च हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवदाय च द्वैरवदाय च नमो हन्त्रे धनीसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मेभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च रुद्राय च नमः स्थित्याय च गुल्याय च नमः पार्याय च आवार्याय च नमः वृतनाय च उतरणाय च नमः आधाराय च लाद्याय च नमः शुष्प्याय च फेन्याय च नमः सकत्याय प्रवाह्याय च नमः हिरण्याय च पर्वत्याय च नमः किंशलाय शयनाय च नमः कपर्धने च परस्ते च नमः गोष्ठाय घोरिष्ठाय च नमः हृदयाय च निविष्प्याय च